एकचत्वारिंशम् संभाषणम्। किंचित् पाठयतु, वत्से आगच्छतु, स्थालिकां स्थापयतु, भोजनं सिद्धम्। अम्ब, किम् अस्मिन् चषके शर्करा आसीत्? चषकं परितः पिपीलिकाः सन्ति। अहो, विस्मितवती आसम्। चषकं क्षालयित्वा स्थापयतु, अनुजम् अपि आह्वयतु। दिलीप उत्पीठिकां परितः पुस्तकानि स्थापितवान् खलु? सदा भवान् पुस्तकानि अव्यवस्थिततया एव स्थापयति। आगच्छतु भोजनार्थम्। दिलीप स्थालिकां परितः मा पातयतु, सम्यक् भोजनं करोतु। भगिनी परितः शब्दस्य एकं वाक्यं वदतु। विद्यालये मम स्नेहितः माम् पृष्टवान्, अहम् एवम् उक्तवान्, देवालयं परितः प्रदक्षिणं करोमि इति। एतत् वाक्यम् अशुद्धम् उत शुद्धमस्ति? वाक्यं शुद्धमेव अस्ति। एतादृशानि अन्यानि वाक्यानि यथा गृहं परितः प्राकारः अस्ति, दीपं परितः कीटाः सन्ति, शिक्षकं परितः छात्राः सन्ति। इदानीं मौनेन खादन्तु, अनन्तरं पाठयतु भवती। भोजनानन्तरं मम प्रकोष्ठम् आगच्छतु, किञ्चित् पाठयतु।